राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 26 गजेन्द्र मोक्षम ट्यून मोक्षार्थ। इन्द्रद्युम्नः पाण्ड्यकण्ठादिराजः त्वद्भक्तात्मा चन्दनात्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमादित्यकामम्। कुम्भोद्भूतिसम्पृतक्रोधभारः स्तप्तात्मा त्वं हस्तिभूयं भजेति शप्त्वादैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। दुक्ताम्बोधेर्मध्यभाजी त्रिकूटे क्रीटञ्चैले यूतपोऽयं वशाभिः सर्वाञ्जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। स्वेन स्तेम्ना दिव्यदेशत्वशक्त्या सोऽयं केतान प्रजानन् कदाचित् शैलप्रान्ते गर्मदान्तः सरस्यां यूतैः सार्धं त्वत्प्रणुन्नोभिरेमे। हुहुस्तावद्धेवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तितोषी स्वकानां। त्वत्सेवाया वैभवादुर्निरोधं युध्यन्तं तं वत्सराणं सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं यतास्त्वम्। आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शूण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोन्वगादित्परात्मन्। श्रुत्वा स्तोत्रं निर्गुणस्तं समस्तं ब्रह्मेशाद्यै नाहमित्यप्रयाते सर्वात्मा त्वं मूरिकारुण्यवेगात् दाक्ष्यारूढः प्रेक्षितो भूः पुरस्तात्। हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्यते दीप्यते स्म। एतद्वृत्तं त्वां च मां च प्रकेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं कदस्त्वं धिष्ण्यं विष्णो पाहि वातालयेश। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।